श्रीरामपञ्चरत्नम्। कञ्जातपत्रायतलोचनाय कर्णावतंसोज्ज्वलकुण्डलाय कारुण्यपात्राय सुवंशजाय नमोऽस्तु रामाय सलक्ष्मणाय विद्युन्निपाम्बोदसुविग्रहाय विद्याधरैः संस्तुतसद्गुणाय वीरावताराय विरोधिहन्त्रे नमोऽस्तु रामाय सलक्ष्मणाय संसक्तदिव्यायुधकार्मुकाय समुद्रगर्वापहरायुधाय सुग्रीवमित्राय सुरारिहन्त्रे नमोऽस्तु रामाय सलक्ष्मणाय पीताम्बरालङ्कृतमध्यकाय पीतामहेन्द्रामरवन्दिताय पित्रे स्वभक्तस्य जनस्य मात्रे नमोऽस्तु रामाय सलक्ष्मणाय नमो नमस्ते अखिलपूजिताय नमो नमश्चन्द्रनिबाननाय नमो नमस्ते रघुवंशजाय नमोऽस्तु रामाय सलक्ष्मणाय इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम्। इति श्रीरामकर्णामृतान्तर्गतं श्रीरामपञ्चरत्नम्।